ॐ श्री दुर्गायै नमः। अथ सप्तश्लोके दुर्गा। शिववाच। देवी त्वं भक्तसुलभे सर्वकार्यविधायिनि कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः। देव्योवाच। शृणु देव प्रवक्ष्यामि कलौ सर्वेषु साधनम् मया तवेव स्नेहेन ब्रह्मा स्तुतिः प्रकाश्यते। ॐ अस्य श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः श्रीदुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः।